सूर्यः पवनः च। आदिवासी लोककथा। एकस्मिन् अपराह्णे पवनः सूर्यः च परस्परं विवादं कुरुतः स्म। अहं विशालवृक्षान् उत्पाटयितुं शक्नोमि, अपि च लक्षाधिकपोतान् निमज्जयितुं शक्नोमि। त्वम् एतादृशं किमपि कर्तुं न शक्नोषि इति पवनः सगर्वम् अकथयत्। सूर्यः अहसत्, स्कन्धम् उत्तोल्य वदत् च, किन्तु एतेन त्वम् अधिकबलवान् इति न सिद्ध्यति। अहं त्वां मेघैः आच्छादयितुं शक्नोमि, किन्तु त्वं माम् एवम् आच्छादयितुं न शक्नोषि इति पवनः अवदत्। सूर्यः केवलं मन्दं विहस्य अवदत्, तथापि अहमेव बलवान् इति मम विचारः। पवनः क्रुद्धः। सूर्यः अधिकबलवान् इति विचारं स नैव अरोचयत्। किमर्थम् आवां परीक्षामेकां न कुर्वः इति वायुः स्वविचारं प्राकटयत्। सः अस्तव्यस्तः अभवत्, निजबलं दर्शयितुं प्रायतत च। चल पश्यावः, कः अधिकगृहाणि पातयितुं शक्नोति इति वायुः सूर्यम् अवदत्। अस्तु, किञ्चित् सरलतया कुर्वः, पश्य तत्र मनुष्यम् एकम् इति सूर्यः अवदत्। पवनः मार्गे चलन्तं मनुष्यम् अपश्यत्। सः सुखेन शूत्करोति स्म। तस्य स्कन्धे एकम् उत्तरीयम् आसीत्। पश्यावः, कः तं प्रथमं मार्गात् उत्पथयितुं शक्नोति इति पवनः अकथयत्। नैव, तत्तु तस्य कष्टाय इति सूर्यः प्रत्यवदत्। पश्यावः, कः तस्य स्कन्धात् उत्तरीयं निस्सारयितुं शक्नोति इति। वायुः आकाशे प्रबलं वहन् सर्वम् अस्तव्यस्तम् अकरोत्। सः अति प्रचण्डः अभवत्। वृक्षे पत्राणि अकम्पन्त, परन्तु मनुष्यः आकाशं प्रति भ्रुकुटीं कृत्वा आत्मानम् उत्तरीयेण आवृत्तवान्। गर्जनशीलाः मेघाः आकाशे आविर्भवन्। पशवः आश्रयं प्रति धावन्तः अगच्छन्। पवनः गर्जितुम् आरभत। मनुष्यः पुनः आत्मानम् उत्तरीयेण आच्छादयत्। शीघ्रमेव मेघाः विप्लुताः अभवन्। पवनः अतीव क्लान्तः जातः। अहं विरमामि, अधिकं कर्तुं नैव शक्नोमि। सः एकस्य मेघस्य उपरि गत्वा विश्रामम् अकरोत्। अधुना मम वारः इति सूर्यः अकथयत्। सः अलसेन जृम्भित्वा निजकिरणान् प्रासारयत्। सः आकाशे अत्यधिकम् उज्ज्वलम् आभात्। शीघ्रमेव सर्वं प्रचण्ड ग्रीष्मकाल इव अभवत्। मनुष्यः उपरि आकाशम् अपश्यत्, अपि च निजललाटात् स्वेदकणान् निस्सारयितुम् अचेष्टत। कियत् विलक्षणवातावरणम् एतत् इति सः आत्मानम् अवदत्। ततः परम्
उत्तरीयं हस्ते धृत्वा अचलत्। त्वं जयसि इति भाति, वायुः अङ्गीकृतवान्। सः हस्तेन करतालम् अकरोत्। वृक्षे पत्राणि मर्मरायन्ते स्म। मनुष्यस्य उत्तरीयं निस्सारयितुं तस्य पातनं न आवश्यकम् इति सूर्यः हसित्वा अकथयत्। तौ मिलित्वा अहृष्यताम् अपश्यतां च सः मनुष्यः पुनः सानन्दं शोधकुर्वाणः मार्गे चलन् आसीत् इति। Hey there! Don't forget to like and share this video. Also, please leave your comments below.